अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी लाओस देशस्य यात्रायाः द्वितीये अन्तिमे च दिने अद्य 19 पूर्वैशिया शिखर सम्मेलने सम्मिलितः भवेत्। हिन्द प्रशान्त क्षेत्रे शान्ति स्थिरता समृद्ध्यर्थं समाह्वान विषयेषु विचारः भवेत्। लाओस देशस्य यात्राक्रमे द्वितीये अन्तिमे च दिने अद्य प्रधानमन्त्री नरेन्द्र मोदी तत्रत्यं राष्ट्रपतिं मिलेत्। तावत् तत्रत्येन प्रधानमन्त्रिणा सोनेक्से सिफण्डन् इत्यनेन समम् अपि कुर्यात् असौ द्विपक्षीयां मन्त्रणाम्। रक्षामन्त्री राजनाथ सिंहः अद्य गंगटोक स्थले आर्मी कमाण्डर्स् कॉन्फरेन्स् इति सैन्यसम्मेलने सहभागितां समाचरेत्। अत्रान्तरे प्रेरणा स्थलम् अपि समुद्घाटयेत् असौ। अपि च क्रीडावार्तायां महिला 20x20 क्रिकेट विश्वचषक स्पर्धायाम् अद्य ऑस्ट्रेलिया पाकिस्तान दलमध्ये भवेत् क्रीडा। तावत् गतदिने क्रीडिते द्वन्द्वे वेस्ट इण्डीज़ दलेन बांग्लादेशदलम् 8 क्रीडकानां हानिपुरस्सरं पराजितम् आसीत्। अपि च सश्रद्धं हर्षोल्लासपूर्वकं च देशे समाचर्यमाणा अस्ति महानवमी। मन्दिरेषु भक्तानां सागरः दृष्टिङ्गतः। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी लाओस देशस्य द्विदिनात्मिकीं यात्राम् उद्दिश्य गतदिने वियंगचान स्थलं सम्प्राप्तः। तत्र प्राप्ते सति लाओस समुदायवासिनः प्रधानमन्त्रिणः मोदिनः भव्यं स्वागतं समाचरितवन्तः। अत्रान्तरे लाओस देशे निवसन्तः भारतीय प्रवासिनः गायत्री मन्त्रपाठमपि कृतवन्तः। तावत् लाओस देशस्य यात्रायाः प्रथमे दिने प्रधानमन्त्री नरेन्द्र मोदी 21तमे आसियान भारत शिखर सम्मेलने सहभागितां समाचरितवान्। ध्येयं यत् ऐषमः भारतम् एक्ट ईस्ट नीतेः दशकम् आमानयति। अत्रावसरे प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् सदस्यदेशाः परस्परं सम्प्रभुतायाः अखण्डतायाः च सम्मानं समाचरन्ति। प्रधानमन्त्रिणा पुनरपि कथितं यत् 21 शताब्दिः भारत आसियान देशानां शताब्दिः अस्ति। हम एक दूसरे के पड़ोसी हैं, ग्लोबल साउथ के साथी सदस्य हैं और विश्व में तेज गति से ग्रो करने वाला क्षेत्र है। हम शांतिप्रिय देश हैं, एक दूसरे की राष्ट्रीय अखंडता और संप्रभुता का सम्मान करते हैं और अपने युवाओं के उज्जवल भविष्य के प्रति हम कमिटेड हैं। मेरा मानना है कि 21वीं सदी एशियन सेंचुरी भारत और आसियान देशों की सेंचुरी है। आज जब विश्व के कई हिस्सों में संघर्ष और तनाव की स्थिति है, तब भारत और आसियान की मित्रता, समन्वय, संवाद और सहयोग बहुत ही महत्वपूर्ण है। आसियान की सफल अध्यक्षता के लिए मैं लाओ पीडीआर के प्रधानमंत्री सोनसाय सिपांदोन को हार्दिक बधाई देता हूं। मुझे विश्वास है कि आज की हमारी बैठक भारत और आसियान साझेदारी में नए आयाम जोड़ेगी। 21तमे भारत आसियान शिखर सम्मेलनावधौ आंकिकीय परिवर्तनम् उद्दिश्य संयुक्त वक्तव्यं प्रकाशितं गतम्। अत्रान्तरे भारत आसियान समूह मध्ये आंकिकीयाधारभूत संरचना सहयोगे सहमतिः अपि सञ्जाता।
तावत् प्रधानमन्त्रिणः मोदी इत्येतस्य लाओ पीडीआर इति देशस्य यात्रावधौ द्विपक्षीयसम्बन्धानां सांस्कृतिकादानप्रदानपरा गतिविधिः अपि दृष्टिं गता। निजयात्रावधौ प्रधानमन्त्री नरेन्द्रमोदी लाओ रामायण इत्येतस्य फा लाक् फा लाम् इत्येतस्य मञ्चनमपि अवलोकितवान्। रक्षामन्त्री राजनाथसिंहः अद्य गंगटोक स्थले आर्मी कमाण्डर्स् कॉन्फरेन्स् इति सैन्यसम्मेलने सहभागितां समाचरेत्। अत्रान्तरे रक्षामन्त्री प्रेरणास्थलमपि समुद्घाटयेत्। प्रथितस्य उद्योगपतेः रतन टाटा इत्येतस्य अन्तिमसंस्कारः ह्यः पूर्णराजकीयसम्मानेन सह मुम्बई महानगर्याः वर्ली क्षेत्रे सञ्जातः। तत्र विविधक्षेत्रीयाः प्रसिद्धाः गणमान्याः उपस्थिताः भूत्वा रतन टाटा इत्येतस्मै श्रद्धाञ्जलिं समभ्यर्पयन्। स्वविशिष्टकर्तव्यादिभिः नूनं रतन टाटा इत्यसौ सर्वदैव समेभ्यः प्रेरकः स्थास्यति। संयुक्तराज्यामेरिकीयः राजदूतः एरिक गार्सेटी इत्यसौ रतन टाटा इत्येतस्य निधनम् आलक्ष्य शोकं प्रकटितवान्। असौ एक्स इत्याख्ये सामाजिकान्तर्जालपटले लिखितवान् यत् भारतं विश्वं च विशालहृदयस्य अपूर्वस्वामिविरहिते अभवताम्। यदा राजदूतरूपेण सेवितुं मम नाम समङ्कितम् अभवत् तदा भारतात् प्रथमं वर्धापनम् अहं तेन रतन टाटा इत्येतेन अवाप्तवान्, येन मदीय गृहनगरस्य सेवायां बहु किमपि कृतम्। अथ दक्षिण कैलिफोर्निया विश्वविद्यालयस्य मण्डले अपि तेन स्वीया सेवा समर्पिता। तेन स्वदेशस्य कृते अधिकसमृद्धेः समानतायाः च भविष्यं दृष्ट्वा अस्माकं जगतः कृते एव वस्तुतः बहु किमपि प्रदत्तम्। तस्य स्मृतिः आशीर्वादः च सुस्थिरतां प्राप्नुयाताम्। नवदिल्ली स्थिते विज्ञानभवने PhD चैम्बर ऑफ कॉमर्स एंड इंडस्ट्रीज इत्येतस्य वाणिज्योद्योगसङ्घस्य 19अधिकैकशततमे वार्षिके सम्मेलने केन्द्रीयः गृहमन्त्री सहकारिता मन्त्री च अमितशाहः भागं गृहीतवान्। वार्षिकसम्मेलनं सम्बोधयन् केन्द्रीय गृहमन्त्री न्यरूपयत् यत् प्रधानमन्त्री नरेन्द्र मोदी 47-2020 देशं पूर्णविकसितराष्ट्रत्वेन निर्मातुं लक्ष्यं निर्धारितवान् अस्ति। एतेन सहैव तस्य लक्ष्यं तु 27-2020 जगतः बृहत्तमार्थिकशक्तिरूपेण अपि भारतस्य स्थापनम् अस्ति इति। आजमगढ़ जनपदे राष्ट्रीय स्वयंसेवक संघस्य कार्यकर्तृवृन्दस्य नाम स्वर्गीय रामचंद्र प्रसाद डॉक्टर रामप्रसाद शिवप्रसादानां प्रतिमानाम् अनावरणं जातम्। प्रतिमानाम् एतासाम् अनावरणं राष्ट्रीय स्वयंसेवक संघस्य दत्तात्रेय होसाबले इत्येतेन विहितम्। एतदवसरे बिलास पुस्थ घासीदास केन्द्रीय विश्वविद्यालयस्य कुलपतिः प्रोफेसर आलोक चक्रवालः अथ महंत बालकनाथ इत्यसौ अपि तेन सह उपस्थितौ आस्ताम्। अत्र कार्यक्रमे अनेकेषां विश्वविद्यालयानां कुलपतिभिः शिक्षाविद्भिः च सह राष्ट्रराज्यस्तरीयाः गणमान्यजनाः बुद्धिजीविनः च अन्ये उपस्थिताः आसन्। दत्तात्रेय होसाबले इत्येतेन तावत् स्वसम्बोधने प्रतिपादितवान् यत् संघः आदर्श जीवनशैली अस्ति। संघः पूर्णतः हिंदू संस्कृतेः गन्धेन च पोषितः अस्ति। कोलकाता विश्वविद्यालयस्य संस्कृतविभागेन एका अन्ताराष्ट्रिया संगोष्ठी समायोजिता। अत्रान्तरे जायमानं देशविदेशेभ्यः समागताः विद्वांसः निजविचारान् प्रकाशितवन्तः। इह अवलोकयन्तु संगोष्ठी परं वृत्तविशेषम्।
कलकत्ता विश्वविद्यालयस्य संस्कृतविभागेन सद्यः पूर्वमेव एका अन्ताराष्ट्रिया संस्कृतसङ्गोष्ठी समायोजिता। एतस्याः संगोष्ठ्याः विषयः आसीत् इण्डोनेशिया देशस्य बालीस्थले संस्कृतशास्त्राणां परम्परा अथ दैनन्दिनजीवने सनातनसंस्कृतेः अभ्यासः इति। दीपप्रज्वालनपुरस्सरं कार्यक्रमस्य शुभारम्भं कलकत्ता विश्वविद्यालयस्य कुलपतिपदासीना अथ इण्डोनेशिया देशस्य प्रोफेसर आई केतुक डोण्डेर् इत्येषः कृतवन्तौ। सम्मेलनं सम्बोधयति कुलपतिवर्या प्रोफेसर शान्ता दत्त डे इत्येषा संस्कृतेन समम् इण्डोनेशिया देशस्य सम्बन्धं ख्यापितवती। Sanskrit is the mother of the all Indian languages. Sanskrit has a significant impact on the Indonesian language also. Many names which as used in Indonesia like Indra, Lakshmi, Saraswati, Rudra, Vayu etc. have also come from Sanskrit. तावत् कलकत्ता विश्वविद्यालयस्य संस्कृतविभागाध्यक्षः प्रोफेसर कमल किशोर मिश्रः संस्कृते सम्भृतस्य ज्ञानस्य प्रसाराय प्रौद्योगिक्याः आवश्यकतां सविशेषं निरूपितवान्। We aim to establish a strong Sanskrit department of oldest university in this part of the world, not only India. ज्ञानस्य प्रसाराय प्रौद्योगिकी टेक्नोलॉजी उपयोगः कर्तुं बृहत् प्रयासः करणीयः। कार्यक्रमे उपस्थितः सुग्रीव राज्य हिंदू विश्वविद्यालयस्य वरिष्ठ प्राध्यापकः प्रोफेसर आई केटुक डोण्डेर् इत्येषः कथितवान् यत् इण्डोनेशियायाः शास्त्रीय परम्परा प्राचीन संस्कृतशास्त्रस्य अथ बाली हिन्दू धर्मस्य शाखात्वेन अस्ति। Indonesia is the Hindu country. Most of Sanskrit used in Indonesian language. All of the teaching of Vyasa, Resi Vyasa, translate to the Javanese language. More than 60% the language of Nusantara come from Sanskrit. So when we discuss about the Sanskrit, this is basic our knowledge, our belief, our sources of our teaching. अत्र संगोष्ठ्यां कलकत्ता विश्वविद्यालयस्य कुलसचिवः प्रोफेसर देबाशीष दासः, अन्ये वरिष्ठाध्यापकाः, गणमान्याः अथ छात्रछात्राः उपस्थिताः अभवन्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ शान्ति शान्ति शान्ति। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।